सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। बीसनामके नगरे कश्चित् कुम्भकारः आसीत्। सः कदाचित् प्रतिदिनम् इव भूमितः मृत्तिकां खनित्वा तां गृहम् आनीतवान्। तत्र जलसेचनं च कृतवान्। प्रातःकाले पादाघातेन तस्याः मर्दनं कृत्वा मृत्पिण्डान् रचितवान्। ततः तान् चक्रे प्रस्थाप्य समानाकारान् अनेकान् घटान् निर्मितवान्। सद्यो निर्मितान् तान् अपक्वान् घटान् सूर्यातपे सन्तप्य कालान्तरे आपाके पक्त्वा स्वकीये आपणे विक्रेतुं स्थापितवान्। एकस्मिन् दिवसे प्रभाते मङ्गलगीतानि गायन्त्यः वस्त्रालङ्कारभूषिताः काचन स्त्रियः तस्य आपणम् आगताः। कुम्भकारम् उक्तवत्यः च, अयि महोदय, एकं घटं ददातु। अस्माकं गृहे भगिन्याः विवाहः निश्चितः अस्ति। तत्र गोत्रजघटरूपेण तस्य स्थापना करणीया अस्ति। अच्छिदं विशुद्धं च घटं ददातु इति। कुम्भकारः अवदत्, भगिन्यः, मम आपणे सर्वे घटाः उत्तमाः एव सन्ति। अनुत्तमाः तु अत्र भवितुमेव न अर्हन्ति। अतः कमपि घटं स्वीकुर्वन्तु। प्रत्येकं घटस्य मूल्यं सपादरूप्यकम् इति। स्त्रियः सानन्दं सपादरूप्यकं कुम्भकाराय दत्त्वा घटम् आदाय मङ्गलगीतानि गायत्यः प्रतिनिवृत्ताः। घटश्च मङ्गलगीतं शृण्वन् ताभिः सह आसीत्। किञ्चित् कालानन्तरं द्वित्राः जनाः तत्र समागताः। ते धौतवस्त्रं धृतवन्तः आसन्। तेषां शिरांसि मुण्डितानि आसन्। तैः उक्तम्, एकं घटं ददातु। पञ्चत्वं गतस्य अस्माकं बन्धोः अन्त्येष्टिकर्मनिमित्तम् अस्य उपयोगः करणीयः अस्ति। किं मूल्यम् अस्य इति। कुम्भकारः अवदत्, कमपि घटं स्वीकुर्वन्तु, परन्तु अस्मिन् प्रसङ्गे मया किमपि मूल्यं न स्वीक्रियते। अहमपि जानामि यत् मया अपि एकस्मिन् दिवसे प्रयाणं कर्तव्यम् एव इति। घटं स्वीकृत्य जनाः प्रतिनिवृत्ताः। तम् आदाय मृतेन सह श्मशानार्थं प्रति प्रस्थिताः च। आपणे स्थितः कश्चन घटः एतत् सर्वं पश्यत् आसीत्। स्वजाति बान्धवयोः सहैव एतादृशीं भिन्नां गतिं दृष्ट्वा सः अपरं समीपस्थं घटम् अवदत्, भ्रातः, पश्यतु एतयोः गतिं स्थितिं च। यद्यपि एतौ सहैव निर्मितौ, पक्वौ, विक्रीतौ च, तथापि एकः घटः अधिकेन मूल्येन क्रीतः सन् मङ्गलगीतगानपूर्वकं भक्त्या समादरेण च नीतः अस्ति। अपरः घटः निर्मूल्यमेव दत्तः सन् मृतेन सह नीयमानः अस्ति इति। एतादृशं वचनं श्रुत्वा
सः कर्तव्यनिष्ठः घटः अवदत्, भ्रातः, जीवनस्य मूल्यं कर्तव्यम् अधिकृत्य निर्धारितं भवति। इमाः भगिन्यः यं घटं गोत्रजघटरूपेण स्थापयिष्यन्ति तं मातृसदृशं मत्वा पूजयिष्यन्ति। नयपरिणीतं वधूवरयुगलं तं मातरं मत्वा शिरसा प्रणम्य गृहस्थाश्रमस्य आनन्दप्राप्त्यर्थं याचिष्यन्ते। परं सः घटः तस्मै वधूवरयुगलाय सुखं दातुं शक्ष्यति न वा इति संशयः। अथ च यः घटः श्मशानभूमिं गतः सः तत्र स्थित्वा मृतात्मनः दाहेन संतृप्तायाः भूमेः प्रशमनं करिष्यति। तदनु तं घटं जनाः दग्नं करिष्यन्ति। तदीयं कलेवरमपि न कोऽपि द्रष्टुं काङ्क्षति। तथापि न तस्य शोकः, यतो हि उभयोः एतदेव अन्तरं यत् एकः जीवन्तं वधूवरयुगलं दग्धुं याति, अपरः अदृष्टेन आत्मबलिदानेन संतप्तान् जनान् उपशमयितुं याति। कर्तव्यनिष्ठस्य घटस्य एतत् वचनं श्रुत्वा सः घटः मौनम् असेवत।